दशकं 72 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द श्रीहरये नमः। कंसोतनारदगिराव्रजवासिनं त्वाम् आकर्ण्यधीर्नहृदयस्सहि गान्धिनेयम् आहूय कार्मुकमकच्चलतो भवन्तम् आनेतुमेन महिनो दहिनाथशायिन् अक्रूरयेष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणां स्वयि धार्यमानान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्राप्तयन् पतिन किञ्चिदभिव्यजानात्। द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परेष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितस्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूयक्रमादिभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवापन पङ्कजाक्ष पश्यन्नवन्दत भवद्विहृतिस्थलानि पांसूष्ववेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तथापि जातात् एवं तु भक्तितरला विरलाः परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावत् तदर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन्भवन्तमयमग्रजवन्तमन्तर्ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तम् सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नाते प्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श दूराद्रतात् समवरुह्य नमन्तमीनम् उत्थाप्य भक्तकुलमौलिमतोपगूहन् हर्षान्विताक्षरगिराकुशलानुयोगी पाणिं प्रगृह्य सबलोत गृहं निनेत नण्डेन साकममिताधरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिह्यतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्भत इति प्रमथाभिरुच्चैराशङ्कितो निशिमरुत्पुरनाथपायाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द।